माधुर्यवारिधिमदाङ्गतरङ्गभङ्गी शृङ्गारसङ्कलितशीतकिशोरवेशम् आमन्दहासललिताननचन्द्रबिम्बम् आनन्दसंप्लवम् अनुप्लवतां मनो मे अव्याजमञ्जुलमुकाम्बुजमुग्धभावैः आस्वाद्यमाननिजवेणुविनोदनादम् आक्रीडतामरुणपादसरोरुहाभ्याम् आर्द्रे मदीयहृदये भुवनाद्रमोजः मणिनूपुरवाचालं वन्दे त्वच्चरणं विभोः ललितानि यदीयानि लक्ष्माणि व्रजविधीषु मम चेतसि स्फुरतु वल्लvi विभोः मणिनूपुरप्रणयिमञ्जुषिञ्जितं कमलावनेचरकलिन्दकन्यका कलहंसकण्ठकलकूजितादृतं तरुणारुणकरुणामया विपुलायतनयं कमलाकुचकलशीभरा पुलकीकृतहृदयं मुरळीरवतरळीकृता मुनिमानसनयनं मम खेलति मदचेतसि मधुराधरम् अमृतम् आमुग्धमर्धनयनाम्बुजचुम्ब्यमानहर्षाकुलव्रजवधूमधुराननेन्दोः आरब्धवेणुरवमादिकिशोरमूर्तेः आविर्भवन्ति मम चेतसि केऽपि भावाः कलक्वणितकङ्कणं करनिरुद्धपीताम्बरं क्रमप्रसृतकुन्तलं कलितबर्हभूषं विभोः पुनः प्रसृतिचापलं प्रणयिनीभुजायन्त्रितं मम स्फुरतु मनसे मदनकेलिसंयोद्धितम्।